श्री दीनबन्धु अष्टकम्। यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेद्य स दीनबन्धुः। चक्रं सहस्रकरचारुकरारविन्दे गुर्वी गदाधरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दुग्गोचरो भवतु मेद्य स दीनबन्धुः। येनोद्वता वसुमती सलिले निमग्ना नग्ना च पाण्डवधूः स्थगिता दुकूलैः सम्मोचितो जलचरस्य मुखोद्रजेन्द्रो दुग्गोचरो भवतु मेद्य स दीनबन्धुः। यस्सादृदृष्टिवशतस्तु सुराः समृद्धिं कोपेक्षणेन धनुजा विलयं व्रजन्ति भीताश्चरन्ति यतोर्कयमानिलाद्या दुर्गोचरो भवतु मेद्य स दीनबन्धुः। गायन्ति सामकुशला यमजम्मकेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषाः पुरुषं शरीरे दुग्गोचरो भवतु मेद्य स दीनबन्धुः। आकाररूपगुणयोगविवर्जितोऽपि मददभक्तानुकम्पननिमित्तगृहीतमूर्तिः यः सर्वगोऽपि कृतशेषशरीरशय्यो दुग्गोचरो भवतु मेद्य स दीनबन्धुः। यस्याङ्घ्रिपङ्कजमणिद्रुमनीन्द्रवृन्दैराराध्ये भवदमानलदाह शान्त्यै सर्वापराधमविचिन्त्य ममाखिलात्मा दुग्गोचरो भवतु मेद्य स दीनबन्धुः। यन्नाम कीर्तनपरः श्वपचोऽपि नूनं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममागमखिलं करुणेक्षणेन दुग्गोचरो भवतु मेद्य स दीनबन्धुः। दीनबन्धाष्टकं पुण्यं ब्रह्मानन्देन भाषितं यः पठेत् प्रयतो नित्यं तस्य विष्णुः प्रसीदति। इति श्रीमत्परमहंस स्वामी ब्रह्मानन्दविरचितं श्रीदीनबन्धु अष्टकं सम्पूर्णम्।